विभक्ति विधायकानां शास्त्राणाम् एकवाक्यता भवति। पुनश्च द्वयेकयोर्द्विवचनैकवचने बहुषु बहुवचनम् इत्यादि शास्त्राणाम् एकवाक्यता भवति। तर्हि एकवाक्यता द्वारा स्वौज समौट इति सूत्रस्य कीदृशः अर्थः सम्पद्यते? तर्हि प्रातिपदिकार्थगतैकत्व विवक्षायां प्रथमायाः एकवचनसंज्ञकः सु प्रत्ययः परः प्रातिपदिकात् पर प्रातिपदिकात् इत्यस्य अधिकारोऽपि वर्तते तत्र। तर्हि प्रातिपदिकात् परः सुप्रत्ययः भवति। एवं रीत्या अर्थः सम्पद्यते। एवञ्च स्वादिविभक्तयः याः सन्ति ताः सर्वाः अपि विभक्तयः क्वचित् प्रातिपदिकार्थगतैकत्वविवक्षायां, क्वचित् द्वित्वविवक्षायां, क्वचित् बहुत्वविवक्षायां, कर्मादीनां विवक्षायां, कर्मगतैकत्वविवक्षायां, कर्मगतद्वित्वविवक्षायाम् एवं रीत्या तत्तत्कारकाणाम् एवं संख्यायाश्च यदा विवक्षा भवति तदा एव एताः विभक्तयः प्रातिपदिकात् उत्पद्यन्ते। तेन सूत्रेण तथैव विभक्तीनां विधानं क्रियते। प्रकृते सात् धनं वनम् इत्यत्र धनघटकः यः धकारः, अकारः, नकारः, अकारः एते सर्वे निरर्थकाः। तर्हि एतेषु संख्यान्वय योग्यता नास्ति, एतेषां कारकत्वं नास्ति। तर्हि संख्याकर्मादीनाम् अभावात् कथं स्वादयः उत्पत्तेरन्? स्वादीनाम् उत्पत्तिः अत्र कथम् आपादयितुं शक्यते? प्रातिपदिकसंज्ञा स्यात् चेदपि स्वादीनाम् उत्पत्तिः भवितुं नार्हति। तो संख्याकर्मादीनाम् अभावात्। अवगतं वा? तर्हि स्वादीनाम् उत्पत्तिः आपादयितुं न शक्यते। तर्हि नास्ति दोषः। इदम् आपादनम् अयुक्तम् इति चेत् ननु संख्याकर्मादेः अभावात् न भविष्यन्ति इति चेत् न एकवचनम् उत्सर्गतः करिष्यते इति सिद्धान्तात् कुम्फडादिभ्यः इव सोः दुर्वारत्वात् इदानीम् उच्यते तथा नास्ति, आपादनं सम्भवति। किं? इत्युक्ते विभक्त्युत्पत्तिः सम्भवति। अत्र कथं सम्भवति इति चेत् तत्र एकवचनम् उत्सर्गतः करिष्यते इति भाष्यकारैः उक्तम्। तत्र अयम् अभिप्रायः वर्तते। भगवता पाणिनिना द्वयेकयोर्द्विवचनैकवचने इति एकं सूत्रं, बहुषु बहुवचनम् इति एकं सूत्रं, सूत्रद्वयं विरचितम्। तत्र भगवता भाष्यकारेण एवं उच्यते, किमर्थं सूत्रद्वयं? द्विवचन बहुवचने इति एकं सूत्रमस्तु। द्विवचन बहुवचने इति एकं सूत्रमस्तु। एवं एकवचनम् इति एकं सूत्रमस्तु। द्विवचनैकवचने इति सूत्रस्य अर्थः द्वित्वे बहुत्वे च विवक्षिते द्विवचनं बहुवचनं च स्यात् इति। द्वित्वविवक्षायां द्विवचनं, बहुत्वविवक्षायां बहुवचनं। अपरं सूत्रमस्ति एकवचनं। तत्र उद्देश्यं किमपि न निर्दिष्टं। कस्य विवक्षायाम् एकवचनं भविष्यति इति नोक्तम्। अस्यां स्थितौ एकत्वस्य विवक्षायां, द्वित्वस्य विवक्षायां, बहुत्वस्य च विवक्षायाम् एकवचनस्य सर्वत्र प्राप्तिः अस्ति। तर्हि उक्तं द्वित्वबहुत्वयोः विवक्षायाम् एकवचनमपि स्यात् इत्युक्त्वा न स्यात्। द्विबह्वोर्द्विवचन बहुवचने द्वित्वबहुत्व विषयतायाम् एकवचनम् इत्यस्य बाधकं भविष्यति इति उक्तम्। तर्हि इदं द्विबह्वोर्द्विवचन बहुवचने इति सूत्रं
एकवचनमिति सूत्रस्य अपवादभूतं सूत्रं भविष्यति। एवञ्च द्वित्वविवक्षायां बहुत्वविवक्षायां च प्राप्तस्य एकवचनस्य अनेन सूत्रेण बाधा भविष्यति। तर्हि द्विबह्वोर्द्विवचन बहुवचने इति अपवादसूत्रम्। उत्सर्गशास्त्रं किम्? एकवचनम्। एकवचनम् उत्सर्गतः यत्र द्वित्वस्य बहुत्वस्य च विवक्षा नास्ति, एकत्वस्य विवक्षा अस्ति इत्यपि नियमो नास्ति। एकत्वस्य विवक्षा अस्तु वा मास्तु वा एकवचनम् उत्सर्गतः भविष्यति सर्वत्र। द्वित्व बहुत्वयोः अभिवक्षायाम् एकवचनं भविष्यति। तत्र संख्यायाः विवक्षा अपेक्षिता इति नास्ति, यतोहि तत्र उद्देश्य कुक्षौ एकत्वस्य प्रवेशो नास्ति। तर्हि एकवचनम् उत्सर्गतः करिष्यते। उत्सर्गतः भवति कुत्र भवति? यत्र द्विबह्वोः अभिवक्षायाम्, द्विबह्वोः अभिवक्षायां सर्वत्र एकवचनमिति शास्त्रेण एकवचनसंज्ञकः प्रत्ययः भवति। तर्हि प्रकृते संख्यायाः अभावेपि, एकत्वादिसंख्यायाः अभावेपि, अन्वययोग्यत्वाभावेपि प्रकृते एकवचनम् उत्सर्गतः करिष्यते। एकवचनमिति इति सूत्रेण एकवचनसंज्ञकः प्रत्ययः अत्र भवितुम् उत्पत्तुम् अर्हति। तथा च इदानीं सोः उत्पत्तिः भवितुम् अर्हति, आपादयितुं शक्यते। अवगतं वा? एकवचनम् उत्सर्गतः करिष्यते। उत्सर्गतः करिष्यते इत्यस्य कः अभिप्रायः? तत्र संख्यायाः विवक्षाय अस्तु वा मास्तु वा, द्वित्वबहुत्वयोः विवक्षायां तु द्विवचन बहुवचने भविष्यतः एकवचनम् उत्सर्गतः भविष्यति, उत्सर्गतः करिष्यते। तत्र संख्यायाः विवक्षायां तात्पर्यं नास्ति। एवञ्च संख्यायाः अभिवक्षायां सत्यामपि तत्र एकवचनसंज्ञकः प्रत्ययः आपादयितुं शक्यते। तस्मात् अस्ति आपत्तिः। तस्मात् अर्थवद्ग्रहणं कर्तव्यम्। अर्थवद्ग्रहणे कृते अनर्थकानां व्यावृत्तिः भविष्यति। अवगतं वा? अग्रे हाँ, हुम किम अत्र संख्या कापि नास्ति। कर्मादीनां मास्तु, प्रातिपदिकार्थे भविष्यति। कर्मादीनां प्रतीतिः नास्ति, मास्तु। एकवचनसंज्ञकः प्रत्ययः यथा हुम फट्, तदेव दृष्टान्तः इदानीं। हुम फटादिभ्यः इव, तत्रापि कर्मादीनां प्रतीतिः नास्ति। हुम इति अव्ययम्, फट् इत्यपि अव्ययं वर्तते। तस्मात् यथा सोः उत्पत्तिः भवति संख्याकर्मादीनाम् अभावेपि, अतएव तस्य पदत्वं सिद्ध्यति। अन्यथा स्वादीनाम् अनुत्पत्तौ तस्य पदत्वं न स्यात्। पदत्वाभावे प्रयोगार्हता न स्यात्, अपदं न प्रयुञ्जीत इति निषेधात्। तर्हि पदत्वसम्पत्त्यर्थं तत्र सुबुत्पत्तिः वक्तव्या। सुबुत्पत्तिः कथं भवितुमर्हति? तर्हि एकवचनम् उत्सर्गतः करिष्यते इति भाष्येण एकवचनसंज्ञकः प्रत्ययः यथा तत्र संख्याकर्मादीनाम् अभावेपि भवति, तद्वत् प्रकृतस्थलेपि संख्याकर्मादीनाम् अभावेपि एकवचनसंज्ञकः प्रत्ययः भविष्यति उत्सर्गतः। तर्हि सोः उत्पत्ति स्यात् इति आपादनं युक्तमेव। उच्यताम्। घटः इत्यादितः एकत्वस्य प्रतीतिः औत्सर्गिकी प्रतीतिः अस्ति। औत्सर्गिकी प्रतीतिः एकत्वस्य भवितुम् अर्हति। किञ्च एकवचनमिति महासंज्ञा वर्तते। एकवचनमिति महासंज्ञा वर्तते। महासंज्ञाकरणं किमर्थं भवति? अन्वर्थत्वाय। अन्वर्थत्वं लाभाय महासंज्ञा क्रियते। अन्वर्थत्वं नाम अर्थं अर्थेन अनुगतम्, अर्थेन सह अनुगतम् अन्वर्थम्।
अथवा अर्थम अनुगतम अन्वर्थम। अन्वर्थत्वं तत्र वर्तते खलु। एक महासंज्ञा अस्ति, तर्हि महासंज्ञाकरणं किमर्थम्? अन्वर्थत्वाय। तर्हि अन्वर्थसंज्ञा एकवचनसंज्ञा वर्तते इति कृत्वा एकत्वस्य तत्र प्रतीतिः भविष्यति। एकत्वे सत्त्वे एव भवति। वस्तुतः एकवचनम् उत्सर्गतः करिष्यति इत्यस्य सर्वत्र प्रतीति सर्वत्र प्रवृत्तिः न भवति। सति गमके एव एकवचनम् उत्सर्गतः करिष्यते इति प्रवर्तते। अन्वर्थसंज्ञा बलात् एकत्वस्य प्रतीतिः तत्र भविष्यति। तत् आगच्छति। सति गमके यत्र गमकम् अस्ति तत्रैव एकवचनम् उत्सर्गतः करिष्यते, एकवचनं भवति। अतः एव धनं वनम् इत्यादिकं प्रत्युदाहरणं नास्ति। वस्तुतः भाष्यकारैः 10 दाडिमानि 6 अपूपाः इति निरर्थकसमुदायः। गमकं नाम प्रमाणम्। यत्र प्रमाणमस्ति एकवचनस्य उत्पत्तौ तत्रैव एकवचनस्य प्रवृत्ति संख्याकर्मादीनाम् अभावेपि भवति। सर्वत्र एकवचनम् उत्सर्गतः करिष्यते इति भाष्यात् सर्वस्माद् एकवचनस्य उत्पत्तिः आपादयितुं न शक्यम्। कुत्र अत्र किमपि प्रमाणं नास्ति। अतः इदं प्रत्युदाहरणं नास्ति, सम्यक् नास्ति। अग्रे शब्दरत्न ग्रंथे अस्य स्पष्टीकरणं भविष्यति, अस्य खण्डनं भविष्यति। हाँ उच्यताम्। यत्र संख्या अस्य तु समाधानम् अभूत् यत् एकवचनम् उत्सर्गतः करिष्यते, पुनः सप्तसु विभक्तिषु कस्य भवेत्? सु इत्यस्यैव प्रथमोपस्थितत्वात् सु इत्यस्य भविष्यति। कर्मादीनाम् अभावः अस्ति इति कृत्वा अमादीनाम् उत्पत्तिः भवितुं नार्हति। तर्हि इदानीं पदसाधुत्वार्थं सु इति प्रत्ययः एव आगमिष्यति केवलम्। च अर्थवद ग्रहण परिभाषया नर्थके न स्यादिति वाच्यम्। इदानीम् एका शंका, उत्तरमपि उच्यताम्। इतोपि किञ्चित् तस्य विशिष्ट रूपोपादान विषयत्वात् जातम्। एतावत्पर्यन्तं ग्रन्थः। शंका ग्रन्थः वर्तते न च अर्थवद्ग्रहणे इति परिभाषया न स्यात्। इदानीं धन वन घटक धनवनादि शब्द घटकानां प्रत्येकं वर्णानां प्रातिपदिक संज्ञा आपाद्यते अर्थवद्ग्रहणाभावे। किन्तु अत्र पूर्वपक्षी शंका कर्ता किं वदति यत् अर्थवद्ग्रहणे नानर्थकस्य ग्रहणमिति अस्ति काचित् परिभाषा। तर्हि तया परिभाषया तस्याः परिभाषायाः अत्र सूत्रे प्रवृत्तिः स्यात्। तथा च अस्य सूत्रस्य कः अर्थः स्यात्? अर्थवान् यो शब्दः अथवा अर्थवत् शब्दस्वरूपस्य प्रातिपदिक संज्ञा स्यात् इति परिभाषया एव अस्य वारणं भवितुम् अर्हति। धनवनादि घटक वर्णाः न अर्थवन्तः इति कृत्वा तेषां वारणं परिभाषया भवितुम् अर्हति। तदेव उच्यते न च अर्थवद्ग्रहण परिभाषया न स्यात्, प्रकृते न स्यात्। पूर्वपक्षी किं मन्यते? अत्र अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः प्रवृत्तिः अस्मिन् सूत्रे भवति, अर्थवत् सूत्रे भवति। तेन अर्थवतामेव शब्दस्वरूपाणां प्रातिपदिक संज्ञा अनेन सूत्रेण विधीयते, न तु अनर्थकानाम्। तथा च धनवनादि घटकानां वर्णानाम् अनर्थकत्वात् तस्य प्रातिपदिक संज्ञा भवितुं नार्हति। अतः अर्थवद्ग्रहणं मास्तु। तदा उच्यते न, तथा वक्तुं न शक्यते, यतोहि सर्वत्र सा परिभाषा न प्रवर्तते। अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा कुत्र प्रवर्तते? यत्र तस्याः परिभाषायाः लिङ्गमस्ति।
या कापि परिभाषा व्याकरणशास्त्रे कुत्र प्रवर्तते यत्र तस्याः परिभाषायाः लिंगं भवति तत्रैव हाँ? सर्वत्र सर्वापि परिभाषा प्रवर्तते वा न प्रवर्तते। अर्थवत् ग्रहणे इति परिभाषा कुत्र प्रवर्तते यत्र तस्याः लिंगं किम् विशिष्ट रूपोपादानत्वं विशिष्टं रूपं स्वरूपं विशिष्टं स्वरूपं यत्र सूत्रे उपादीयते शब्दस्य किंचित शब्दस्य विशिष्ट रूपम् उपादाय यदा सूत्रेण कार्यं क्रियते तदानीमेव अर्थवत् ग्रहणे इति परिभाषया तत्र अर्थवत् इत्यस्य उपस्थितिः भवति। विशिष्ट रूपम् इत्यस्य आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकं पदम् आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकं पदम् इत्यर्थः। आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकं पदम् इति विशिष्टं रूपम् इत्यस्य अर्थः। विशिष्ट रूपं नाम यस्मिन् सूत्रे शब्दः स्वाम् आनुपूर्वीमेव बोधयति स्वाम् आनुपूर्वीं बोधयति आनुपूर्वीम् एव बोधयति। यथा अग्नेर्ढक् इति अस्ति तत्र अग्नि इत्यानुपूर्वीकः यः शब्दः अग्निशब्देन कस्य उपस्थितिः भवति आनुपूर्व्यवच्छिन्नस्य। आनुपूर्वी इत्युक्ते किं भवति यथा अकारोत्तरवर्ति गकारोत्तरवर्ति नकारोत्तरवर्ति इत्वम् इति आनुपूर्वी अग्निशब्दस्य। आनुपूर्व्यवच्छिन्नः अग्निशब्दः तर्हि अग्नि इति शब्देन आनुपूर्वी अग्नित्व रूप अग्निशब्दत्व रूपं रूपाया आनुपूर्वी तदवच्छिन्नस्य अग्नि इति शब्दस्य उपस्थितिः भवति विशेष्यतया। तर्हि अग्निशब्दः कीदृशः अस्ति आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकशब्दः भवति। तत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः प्रवृत्तिः भवति। एवमेव यथा प्रादुहोढोढ्येशैष्येषु इति अस्ति। प्रादुहोढोढेशैष्येषु अत्र किमस्ति प्राक् प्रशब्दघटकाकारात् ऊह ऊढ ऊढि एष एष्य एतेषु शब्देषु परेषु तद्घटकेषु अचि अक्षुपरेषु पूर्वपरयोः वृद्धिः अनेन विधीयते। तत्र ऊह ऊढ ऊढि एष एष्य इति एतेषां शब्दानाम् उपादानं वर्तते विशिष्ट रूपोपादानं। तत्र ऊढ इति विशिष्ट रूपं वर्तते अतएव ऊढ इति शब्दे परे एव अतः किं भवति विशिष्ट रूपोपादानं भवति इति कृत्वा अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा प्रवर्तते। एवञ्च अर्थवान् यो ऊढ शब्दः अर्थवान् यो ऊह शब्दः तस्मिन् तद्घटके अचिपरतः एव पूर्वपरयोः स्थाने वृद्धिः विधीयते। तेन प्रोढवान् इत्यत्र वृद्धिः न इति कौमुद्यामस्ति। प्रऊढवान् इत्यत्र ऊढवान् घटकः ऊढ शब्दः यः वर्तते सः अनर्थकः। ऊढवान् घटकः ऊढ शब्दः अनर्थकः अस्ति इति कृत्वा तादृश आनुपूर्व्यः अत्र सत्त्वेपि अत्र अनर्थकत्वात् प्रादुहोढोढ्येशैष्येषु इति सूत्रघटक ऊढ शब्देन अस्य ग्रहणं न भवति। तथा च प्रोढवान् इत्यत्र वृद्धिः न भवति। अवगतम्? तर्हि प्रकृतसूत्रे तथा किमपि अस्ति वा अर्थवत् अधातु अप्रत्ययः प्रातिपदिकम् आनुपूर्व विशिष्ट रूपोपादानम् अस्ति वा अत्र विशिष्ट रूपोपादानं किमपि नास्ति।
नास्ति खलु। अतः विशिष्टरूपोपादानं नास्ति इति कृत्वा अर्थवद्ग्रहणपरिभाषायाः लिङ्गं नास्ति। अतः अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः अत्र प्रवृत्तिविषयता नास्ति। तस्मात् तया परिभाषया अर्थवतामेव शब्दस्वरूपाणां प्रातिपदिकसंज्ञा भविष्यति इति वक्तुं न शक्यते। अवगतम्? अत्र लिङ्गं नास्ति। यत्र लिङ्गमस्ति तत्रैव प्रवर्तते, यथा प्रादुः ढेशैश्चेषु। अत्र शब्देन परिभाषा रक्षते वा? तत्शब्देन तच्छब्दः कुत्र अस्ति? तस्याः इति। तस्याः परिभाषायाः विशिष्टरूपोपादानविषयत्वात्। परिभाषा इति वा सामान्य अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणमिति परिभाषायाः उच्यताम्। उच्यताम्। अधातु इति इत्यादि पर्युदास बलेन यद्यपर्थत्वं लभ्यते तथापि उत्तरार्थं तत् तदित्युक्तम् इति उक्तम्। इदानीम् अर्थवत् इति इत्यस्य लाभः अधातुरिति पर्युदासेन भवितुम् अर्हति। ह्यः अस्माभिः विचारितम् अधातुः अप्रत्ययः इत्यादि पर्युदासः वर्तते, तेन अर्थवद् इत्यस्य लाभः भवितुम् अर्हति। कथम्? अधातुः इत्यस्य धातु भिन्नः धातु सदृशः इत्यर्थः। तत्र सादृश्यम् अर्थवत्वेन गृह्यते। तत्र इतोपि प्रमाणं बहुलक्ष्यसंस्कार सिद्धि मूलक व्याख्यान रूप प्रमाणादपि अर्थवत्वेनैव सादृश्यं ग्राह्यम्। बहुलक्ष्यसंस्कार मूलक व्याख्यानात् किमर्थम् अर्थवत्वेन सादृश्यं ग्राह्यं? तेन किं भवति इति चेत् बहूनां लक्ष्याणां संस्कारः भवति। अर्थवत्वेन यदि सादृश्यं गृह्येत तथा सति बहूनां लक्ष्याणां संस्कारः भवति इति कृत्वा भूयोनुग्रहन्यायेन अर्थवत्वेनैव सादृश्यं ग्राह्यम्। अन्येपि धर्माः यद्यपि सम्भवन्ति, व्यापकीभूताः धर्माः, तथापि तेन रूपेण सादृश्यं न ग्राह्यम्, अर्थवत्वेनैव सादृश्यं ग्राह्यम्। तर्हि अस्मिन् सूत्रे अर्थवद्ग्रहणं वस्तुतः अस्य प्रयोजनं किमपि नास्ति। अधातुरिति पर्युदासेनैव अर्थवत्वस्य लाभः भवितुम् अर्हति। तेन न्यायेन नैव युक्तम् अन्यसदृशाधिकरणे तथा ह्यर्थगते। अस्य अभिप्रायः नययुक्तम् इव युक्तं यद्भवति पदं तत् अन्यस्य इत्युक्ते नयुक्तं यत् पदम् अस्ति खलु तस्य यो अर्थः तदपेक्षया अन्यः यः अर्थः, अथ च नयुक्तं यत् पदं तस्य यो अर्थः तत् सदृशः यः अर्थः तम् अर्थं बोधयति तत्पदम् इति। नैव युक्तमन्यसदृशाधिकरणे तथा हि अर्थगतिः इत्युक्ते तथा हि लोके अर्थस्य प्रतीतिः जायते। अयं लौकिकन्यायः। लोकन्यायसिद्धा वर्तते इयं परिभाषा, लोकन्यायसिद्धा। अन्यः इत्युक्ते भिन्नः। धर्मः इत्युक्ते अत्र अधिकरणं द्रव्यं ग्राह्यं। नयुक्तम् इव युक्तं च यत् पदं तत् पदं स्वार्थापेक्षया अन्यम् एवं स्वसदृशं स्वार्थसदृशं च अधिकरणं बोधयति। अधिकरणं नाम द्रव्यं। द्रव्यं नाम लिंगसंख्यान्वयी अर्थम् इत्यर्थः। तद् बोधयति। अवगतं वा? यथा तथा हि अर्थगतिः, अर्थस्य गतिः प्रतीतिः लोके तथैव भवति।
न हि अब्राह्मणमित्युक्ते लोष्ठमानीय कृति भवति इति भाष्यवचनम्। अब्राह्मणमानय न हि अब्राह्मणमानय इत्युक्ते अब्राह्मणमानय इति उक्तं, तर्हि किम् इदं स्वीकृत्य गच्छति? इदमपि अब्राह्मणं, ब्राह्मणभिन्नम् इदमपि अस्ति खलु, तर्हि एतस्य आनयनं भवति वा? न भवति। किन्तु ब्राह्मणभिन्नस्य ब्राह्मणसदृशस्यैव आनयनं भवति। लोष्ठस्य, लोष्ठ आयरन् इति भवति, लोष्ठस्य तत्र पत्थर इत्यादीनाम् इष्टिकादीनाम् आनयनं न क्रियते। न हि अब्राह्मणम् आनय इत्युक्ते लोष्ठम् आनीय कृति भवति। एवञ्च तथा न भवति, लोके तथा नास्ति। ब्राह्मणम् इत्युक्ते ब्राह्मणभिन्नं ब्राह्मणसदृशमेव आनयति, तथैव अर्थस्य प्रतीतिः भवति इति कृत्वा शास्त्रेऽपि तथैव अस्ति। अप्रत्ययः इत्युक्ते अधातुः इत्युक्ते धातुभिन्नः धातुसदृशः कश्चन ग्राह्यः, अर्थवान् ग्राह्यः। तर्हि अर्थवत्वेन सादृश्यम् अत्र गृह्यते। तर्हि अर्थवत्वेन अर्थवत्वस्य लाभः अर्थवत्पदाभावेऽपि सम्भवति। तर्हि सूत्रे अर्थवत्पदं किमर्थम्? तेनैव वारणं धनवनादिघटकानां वर्णानां प्रातिपदिकसंज्ञायाः वारणमपि सिद्ध्यति खलु। तर्हि अस्मिन् सूत्रे अर्थवद्ग्रहणं किमर्थं? तर्हि उच्यते उत्तरार्थं तत्। उत्तरसूत्रे अनुवृत्त्यर्थम् अस्मिन् सूत्रे अर्थवद्ग्रहणं कृतम्। तर्हि उत्तरसूत्रे अनुवृत्त्यर्थम् अत्र किमर्थम्? उत्तरसूत्रे एव क्रियताम्, इयं शङ्का भवति। अस्तु, अग्रे पठितं च सुप्तिङन्तम् इति सूत्रे भाष्ये ध्वनितं। ध्वनितं तत्र सुप्तिङन्तं पदम् इति सूत्रे भाष्ये ह्यः अस्माभिः उक्तम् अर्थवदिति वर्तते, कृत्तद्धितान्तं चैवार्थवत्, न केवलाः कृतस्तद्धिता वा इति भाष्यं वर्तते। तत्र कैयटोपाध्यायैः अर्थवद्ग्रहणानुवृत्तिसामर्थ्यात् इति उक्तम्। अर्थवद्ग्रहणानुवृत्तिसामर्थ्यात् कृत्तद्धितान्तस्यैव ग्रहणमत्र भवति। अभिव्यक्ततरः लोके प्रसिद्धः यः अर्थः स एव अर्थः अत्र ग्राह्यः। अर्थवद्ग्रहणानुवृत्तिसामर्थ्यात् इत्युक्तम्। तर्हि तस्मिन् भाष्ये अर्थवदिति वर्तते इति उक्तं भाष्यकारैः। अर्थवदिति वर्तते, कुत्र वर्तते? कृत्तद्धित इति सूत्रे वर्तते। तर्हि उत्तरसूत्रे उत्तरार्थम् अर्थवत् इति तु भाष्येण ध्वनितमस्ति। भाष्ये उक्तमस्ति तत्र अर्थवदित्यस्य अपेक्षा वर्तते। अर्थवदित्यनुवृत्तिसामर्थ्यादेव तादृशः अर्थः गृह्यते। कृत्तद्धितान्तस्य तेन सूत्रेण प्रातिपदिकसंज्ञा विधीयते। तर्हि तत्र अर्थवदित्यस्य प्रयोजनमस्ति। अतः तत्र अनुवृत्त्यर्थम् उत्तरार्थम् अस्मिन् सूत्रे अर्थवद्ग्रहणं कृतमस्ति। अवगतं वा? उत्तरार्थं तत् इत्युक्ते उत्तरसूत्रे अनुवृत्त्यर्थं किं प्रमाणं? सुप्तिङन्तं पदम् इति सूत्रस्थं भाष्यं प्रमाणं। कथम्? अर्थवदिति वर्तते। कुत्र? कृत्तद्धितसमासाश्च इत्यत्र अर्थवदिति वर्तते। कृत्तद्धितान्तं चैव अर्थवत्, न केवलाः कृतस्तद्धिता वा इति भाष्यकारैः उक्तम्। तर्हि तत्र अर्थवदिति वर्तते इति कण्ठरवेण उक्तम्। अर्थवदित्यस्य अनुवृत्तिः तत्र वर्तते, अर्थवदित्यस्य अनुवृत्तिः तत्र अपेक्षिता। तदनुवृत्ति तद्ग्रहणसामर्थ्यादेव तादृशः अर्थः गृह्यते। कीदृशः अर्थः? एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वरूपः अर्थः। लोके प्रसिद्धः यः अर्थः, प्रशस्तः अर्थः, सः गृह्यते। स च अर्थः केवलस्य कृतः, केवलस्य तद्धितस्य
न संभवति इति कृत्वा तत्र तदन्त विधि क्रियते। अतएव कृदन्त तदादेः तद्धितान्त तदादेः प्रातिपदिक संज्ञा भवति तत्र, अन्यथा संज्ञा विधौ इति निषेधः स्यात्। अवगतं खलु? एतत् सर्वं वर्तते तत्र। तर्हि एतत् भाष्येण निषद् भाष्य संदर्भेण किं ज्ञायते? उत्तरार्थम् अर्थवत् ग्रहणम् अपेक्षितमस्ति। उत्तरसूत्रे अनुवृत्त्यर्थम् अर्थवत् ग्रहणस्य अपेक्षा वर्तते। अवगतं वा? उभयस्मिन्नपि पक्षे संज्ञाविधौ इति परिभाषायां संकोचः कर्तव्यः। संज्ञाविधौ इति परिभाषायां तु संकोचः कर्तव्यः एव। संज्ञाविधौ इति निषेधः न प्रवर्तते। न भवति, अतः प्रत्ययस्य न भवति। कस्य भवति? प्रत्ययान्तस्य भवति। किन्तु प्रत्ययान्त इति अर्थः कथं लब्धुं शक्यते? संज्ञाविधौ इति निषेधः भवति खलु। अतः अर्थवत् ग्रहणानुवृत्ति सामर्थ्यात् संज्ञाविधौ इति निषेधः अत्र न प्रवर्तते। अस्तु, अर्थवत्वं लभ्यते तथापि उत्तरार्थं तत् इति उक्तम्। यत्तु आहुः पर्युदासो नार्थवत्वं गमयति अनर्थकयोः अपि धातु प्रत्ययोः दर्शनात्। किम् उच्यताम्? अनुवर्तते। भवति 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 तथापि भवति। उत्तरसूत्रे वक्तुं शक्यते किन्तु अत्र मूले एकं प्रयोजनम् उक्तम् इह किञ्चित् रपो इति न्यायेन नैव युक्तन्यायस्य अनित्यत्वं ज्ञाप्यते अर्थवत् ग्रहणे। किन्तु तस्य अनित्यत्व ज्ञापने भाष्य सम्मत दृढ़तरं किमपि फलं नास्ति, दृढ़तर फलं नास्ति। तथा च अर्थवत् इत्यस्य ग्रहणं नावश्यकम्। तर्हि उत्तरसूत्रे अप्रत्ययः इत्यस्य सम्बन्धः भवति। अप्रत्ययः इत्यस्य सम्बन्धः भवति। अप्रत्ययः इत्यस्य सम्बन्धः भवति चेत् तत्र किं भवति? तत्र पर्युदासः वर्तते इति कृत्वा तेनापि अर्थवत्वस्य लाभः भवति। तेनापि अर्थवत्वस्य लाभः तत्र भवति। अवगतं वा? उत्तरसूत्रे अप्रत्ययः इत्यस्य सम्बन्धः अस्ति। तेन पर्युदासस्य तत्र अप्रत्ययपर्युदासः अस्ति, तेनापि अर्थवत्वस्य लाभः सम्भवति। किम्? अप्रत्ययः इति सम्बध्यते तत्र आगच्छति, सर्वं क्रमेण आगच्छति खलु, सर्वम् आगच्छति। अप्रत्ययः सम्बध्यते चेत् कथं सूत्रार्थः भवेत्? प्रत्यय भिन्नः यः कृत् अथवा प्रत्ययान्त तदादि भिन्नः यः कृदन्त तदादि एवम् अर्थः सम्भवति वा? तथा न सम्भवति। कीदृशः अर्थः करणीयः? सर्वोऽपि विचारः शब्दरत्नग्रन्थे वर्तते, क्रमेण भवतु। इदानीं कस्मिन् प्रसंगे एतद् वक्तव्यम्, एतत् सर्वं क्रमेण आगच्छति चेत् सम्यक्। अवगतं वा भवद्भिः? अत्र तु किमपि प्रयोजनं नास्ति। कुत्र अस्ति? उत्तरसूत्रे प्रयोजनम् अस्ति। एतावता ग्रन्थेन किम् आयातम्? अत्र सूत्रे यत् अर्थवत् ग्रहणं कृतं तत् किमर्थमस्ति? उत्तरार्थं वर्तते। एतावत् अवधार्यताम् इदानीं। यत्तु आहुः पर्युदासो नार्थवत्वं गमयति अनर्थकयोः अपि धातु प्रत्ययोः दर्शनात्। इदानीं
यत्तु इत्यनेन शंका का शंका भवद्भिः किमुक्तं पर्युदासेन अर्थवत्वस्य लाभः भविष्यति अधातुरिति पर्युदासेन अप्रत्ययः इति पर्युदासेन अर्थवत्वस्य लाभः भविष्यति अस्मिन् सूत्रे अर्थवत् ग्रहणस्य किमपि प्रयोजनं नास्ति अर्थवत् ग्रहणम् उत्तरार्थं वर्तते इति उक्तं खलु इदानीं शंकाकर्ता किं वदति पर्युदासेन अर्थवत्वस्य लाभः भवितुं नार्हति कथं नार्हति पर्युदासः नाम तद्भिन्नः तत्सदृशः ग्राह्यः सादृश्यञ्च तत्र अर्थवत्वेन इत्युक्ते सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतेन धर्मेण ग्राह्यः इत्येव खलु तर्हि सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतः धर्मः अर्थवत्वम् अस्ति इति कृत्वा भवद्भिः अर्थवत्वेन सादृश्यं गृहीतम् अतः अर्थवत्वस्य लाभः जातः किन्तु शंका पूर्वपक्षी किं वदति अत्र अर्थवत्वं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतः धर्मः नास्ति पर्युदासेन अर्थवत्वस्य लाभः भवितुं नार्हति यत्तु पर्युदा पुनः उच्यताम् यत्तु यत्तु आहुः पर्युदासो नार्थवत्वं गमयति पर्युदासः नार्थवत्वं गमयति कुतः अनर्थकयोरपि धातु प्रत्ययोः दर्शनात् तादृशः अपि धातुः अस्ति यत्र अर्थवत्वं नास्ति धातुत्वं वर्तते किन्तु अर्थवत्वं नास्ति प्रत्ययः अपि तादृशः अस्ति यत्र प्रत्ययत्वम् अस्ति तत्र अर्थ व्यापकीभूतः धर्मः व्यापकीभूतेन धर्मेण सादृश्यं ग्राह्यम् इत्युक्ते यत्र यत्र धातुत्वं तत्र तत्र अर्थवत्वेन भाव्यं यत्र यत्र प्रत्ययत्वं तत्र तत्र अर्थवत्वेन भाव्यं तदा एव खलु अर्थवत्वं व्यापकीभूतधर्मः भविष्यति किन्तु तथा नियमो नास्ति यत्र यत्र धातुत्वं तत्र तत्र अर्थवत्वं यत्र यत्र प्रत्ययत्वं तत्र तत्र अर्थवत्वम् इति नास्ति कुत्र व्यभिचारः उच्यते अग्रे पठतु अधीते यावकः इति अधिपूर्वस्यैव इङ्गः प्रयोगात् विशिष्ट एव अर्थवान् न तु केवलः इङ् अध्ययने इत्यर्थनिर्देशस्तु अव्यवे अस्तु न तु केवलः एतावत्पर्यन्तं ग्रन्थः अधीते यावकः इत्यादिषु स्थलेषु अधीते इत्यत्र कः धातुः अस्ति धातुः कः इङ् तर्हि केवलः इङ् इङ् इत्युक्ते इ केवलस्य इ इत्यस्य कः अर्थः वर्तते कदापि इङ् धातुः केवलस्य इङ् धातोः प्रयोगः भवति वा अधिपूर्वकस्यैव इङः प्रयोगः भवति अधीङ् अधीङ् इत्यस्यैव प्रयोगः सर्वत्र भवति तर्हि अध्ययनमिति यः अर्थः सः कस्य अर्थः अधीङ् इत्यस्यैव अर्थः केवलस्य इङ् इत्यस्य कुत्रापि अध्ययनम् इति अर्थः दृष्टो वा नास्ति तर्हि धातुत्वं कुत्र अस्ति इ इत्यत्र इङ् इत्यत्र किन्तु तत्र इङ् इत्यत्र केवलस्य इङ् इत्यस्य कुत्रापि प्रयोगः नास्ति तत्र अर्थवत्वं नास्ति तत्र अर्थवत्वं अधीङ् इति समुदायस्यैव अर्थवत्वम् अध्ययनरूपार्थवत्वम् अध्ययनम् इत्यर्थस्य प्रतीतिः अधि उपसर्गपूर्वक इङ् अध्युपसृष्टात् इङ् धातोरेव अध्ययनरूपार्थस्य प्रतीतिः भवति केवल इङ् धातोः तादृशस्य अर्थस्य प्रतीतिः न भवति भवति वा न भवति तर्हि तत्र धातुः इति यः वर्तते सः अनर्थकः तत्र धातुत्वमस्ति किन्तु अर्थवत्वं नास्ति तर्हि यत्र यत्र धातुत्वं तत्र तत्र अर्थवत्वम् इति वक्तुं शक्यते न शक्यते तर्हि अर्थवत्वं व्यापकीभूतः धर्मः जातः न जातः तर्हि तेन रूपेण सादृश्यं नैव धर्तुं शक्यते तदा अधातु इति पर्युदासेन अर्थवत्वस्य लाभः न भवितुमर्हति एवमेव यावकः इत्यत्र याव एव यावकः
याव पदस्य यः अर्थः वर्तते स एव अर्थः यावक इति पदस्यापि अस्ति। यावः इत्युक्ते तद् भवति खलु तत्र अलक्तः, हिंदी भाषायाम् अल्ता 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 इति उच्यते। पादयोः तत्र स्त्रीभिः तत्र पादयोः एवं रक्तं भवति, तत् आल्ता इति उच्यते, अलक्तः संस्कृतभाषा। तर्हि यावपदस्य अपि स एव अर्थः, यावक इति पदस्यापि स एव अर्थः। तत्र क इति कन् प्रत्ययः अत्यन्त स्वार्थिकः कन् प्रत्ययः अस्ति, तस्य कोऽपि अर्थः नास्ति। तर्हि अर्थः नास्ति, तर्हि प्रत्ययत्वं तु वर्तते तस्य, तत्र प्रत्ययत्वम् अस्ति किन्तु अर्थवत्वं नास्ति। तर्हि यत्र यत्र प्रत्ययत्वं तत्र तत्र अर्थवत्वम् अस्ति वा? नास्ति, नास्ति। अतः अर्थवत्वं प्रत्ययत्वस्यापि व्यापकीभूतः धर्मः न भवितुमर्हति। तर्हि अप्रत्ययः इति पर्युदासेनापि अर्थवत्वस्य लाभः भवितुं नार्हति, अधातुरिति पर्युदासेनापि अर्थवत्वस्य लाभः भवितुं नार्हति। धातु प्रत्ययोः निरर्थकयोरपि धातु प्रत्ययोः दर्शनम्। अधीते यावकः इत्यादौ विशिष्ट एव अर्थवान्, अधीन् इत्येव अर्थवान्, न तु तद्घटकः इन्, तस्य अध्ययनम् इति अर्थः न। अधीन् इत्यस्यैव अर्थः अध्ययनं। विशिष्ट एव अर्थवान्, अधिविशिष्टः इङ् एव अर्थवान्, न तु केवलः, न तु केवलः इङ् अर्थवान्। तर्हि तत्र धातुत्वमस्ति किन्तु अर्थवत्वं नास्ति। एवं याव शब्दे अग्रे उच्यताम्, कस्य अस्ति क्रमः? इङ्गध्ययने इत्याद्यर्थनिर्देशस्तु अवयवे समुदायार्थारोपः। तत्र शङ्का भवति, अधि इङ् विशिष्ट एव अर्थवान् अस्ति चेत् विरोधः भवति। धातुपाठे भगवता पाणिनिना इङ् अध्ययने इति अर्थनिर्देशः, तर्हि तेन विरोधः भवति। तत्र तु केवलस्य इङ् इत्यस्यैव अर्थनिर्देशः क्रियते। तर्हि उच्यते तथा न, विरोधो नास्ति। इङ् अध्ययने इत्यादि अर्थनिर्देशस्तु अवयवे समुदायार्थारोपात्। वस्तुतः समुदायः यः वर्तते अधि इ इति अनयोः उपसर्गस्य धातोश्च यः समुदायः अस्ति तत्रैव अध्ययनरूपक्रियावाचकत्वं वस्तुतः अस्ति। तद् यत् क्रियावाचकत्वम् अस्ति समुदाये विद्यमानं क्रियावाचकत्वं, तत् क्रियावाचकत्वं समुदायस्य अवयवे इकारे, केवले इकारे आरोप्य इङ् अध्ययने इति अर्थनिर्देशः सूत्रकारैः क्रियते। आरोपितं तत् अर्थवत्वं तत्र आरोपितम् अस्ति, केवले इकारे अर्थवत्वम् आरोपितम् अस्ति। आरोपितं इत्युक्ते आरोपितम् इत्युक्ते नास्त्येव, वस्तुतः वस्तुतः नास्ति। यत्र वस्तुतः न भवति तत्रैव आरोपः अस्माभिः क्रियते खलु। आरोपः कुत्र क्रियते? यत्र वस्तुतः सः धर्मः न भवति तत्रैव अस्माभिः आरोपः क्रियते। तर्हि आरोपितं तद् वस्तुतः नास्ति। तत्र आरोपितम् अर्थवत्वम् आदाय क्रियावाचकत्वम् आदाय इङ् अध्ययने इत्यादि अर्थनिर्देशः वर्तते, न तु वास्तवम् अर्थवत्वम्। अर्थवत्वे अभिप्रायः ऋषीणाम्। इङ् इत्यस्य अध्ययनमिति वास्तवः अर्थः इत्यर्थे अभिप्रायः ऋषीणां नास्ति, आरोपितम्। इङ् इत्याद्यर्थनिर्देशस्तु समुदाये अवयवे समुदायार्थारोपात् उच्यते। किं प्रकृत्या सत्यं सर्वम् इदानीं किमस्ति? वस्तुतः अर्थवत्वं कुत्र अस्ति? वाक्ये, अन्यत्र कुत्रापि नास्ति। तत्र वाक्यस्फोटः अस्माकं सिद्धान्तः।
तस्यैव इदानीम् उपक्रमः इदानीं क्रियते। अग्रे वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थिति वैयाकरणानां मतस्थिति सिद्धान्तः परमः सिद्धान्तः अस्माकं सिद्धान्तः कः अस्ति? वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति। पदस्फोटोऽपि नास्ति, पदस्फोटः स्वीक्रियते, वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, व्यवहारः, किन्तु निष्कर्षे अतिनिष्कर्षे वाक्यस्फोटः एव। तत् पदस्फोटोऽपि न पारमार्थिकः, पदस्फोटोऽपि न पारमार्थिकः, सोऽपि कल्पितः एव। वस्तुतः वाक्यं यद् वर्तते खलु, वाक्यम् इत्युक्ते अस्माभिः उच्यमानं वाक्यं न, तन्न स न स्फोटः। स्फोटः यः अस्ति, स्फुटत्यर्थो अस्मात् इति स्फोटः। येन यत्र अर्थबोधकत्वम् अस्ति, तत्र अर्थबोधकत्वं कुत्र अस्ति इत्युक्ते अस्माभिः यद् उच्यते, अस्माभिः यस्य वाक्यस्य उच्चारणं क्रियते, सा तद्वाक्यं तु वैखरी रूपं भवति। तत्र अर्थबोधकता नास्ति, तस्य शक्त्याश्रयत्वं नास्ति। किन्तु स्फोटः एकः अस्ति, सः कीदृशः? सः श्रवण अगोचरः, श्रुति अगोचरः अस्ति, किंच निरवयवः, तत्र अवयवाः न सन्ति। देवदत्तः गच्छति इति यथा श्रूयते खलु, तत्र देवदत्तः इति एकं पदं, गच्छति इति एकं पदं, तत्र गच्छति इत्यत्रापि गच्छति इति विभागः, देवदत्तः इत्यत्र देवदत्तसु इति विभागः। एतत् अयं विभागः तत्र स्फोटे नास्ति। पदेन वर्णा विद्यन्ते वाक्येष्ववयवा न च अत्यन्तं प्रविवेको न कश्चन। निरवयवः सः स्फोटः, तत्र कोऽपि अवयवः नास्ति, पदमपि नास्ति। अयं काल्पनिकः विभागः, पदविभागः, वाक्ये पदानां विभागः, पदेषु प्रकृतिप्रत्यय विभागः, सर्वः कल्पितः विभागः, वास्तविकः नास्ति एतत् सर्वम्। अयं प्रत्ययः यावकः इत्यत्र कः प्रत्ययः? कन् इति अस्त्येव नहि। सः विभागः, प्रकृतिः, प्रत्ययः, एतत् सर्वं वास्तविकं नास्ति, वास्तविकं नास्ति किमपि, सर्वं मिथ्याभूतं। व्याकरणशास्त्रेण किं क्रियते? सर्वं मिथ्याभूतमेव प्रतिपाद्यते। अयमत्र प्रत्ययः, इयमत्र प्रकृतिः, एतत् सर्वं मिथ्याभूतमस्ति, वास्तविकं किमपि नास्ति। वञ्चनास्थानापन्नं भवति, एतत् सर्वं वञ्चना क्रियते, किन्तु अन्यः उपायः नास्ति। अयम् उपायः अग्रे आगच्छति, सर्वोऽपि विषयः मूले एव भवति, स्फुटी भविष्यति मूले। अग्रे कस्य क्रमः? एवं कञ्चापि अनर्थकः यावशब्दादपि तदर्थप्रतीतेः। एवं कन् अपि अनर्थकः, तत्र कन् प्रत्ययः अपि अनर्थकः। यतो यावशब्दादपि तदर्थस्य प्रतीतिः, यावकशब्दात् यस्य अर्थस्य प्रतीतिः भवति तस्यैव अर्थस्य यावशब्दादपि। वृष, वृषभ, वृषः उच्यतां वा वृषभः उच्यतां वा, तत्र भ इत्यस्य कः अर्थः? कोऽपि अतिरिक्तः अर्थः नास्ति, निरर्थकः। एवञ्च प्रत्ययत्वम् अस्ति किन्तु अर्थवत्वं नास्ति इति, अतः अर्थवत्वेन सादृश्यं धर्तुं न शक्यते। अवगतम्? अग्रे एवं यथा तत्र इङ् अधि विशिष्ट एव अर्थवान् अस्ति, तद्घटकः इङ् अनर्थकः, तद्वत् अत्रापि इत्युक्ते एवम् इत्युक्ते सा तत्र यथा तत्र अर्थवत्वं नास्ति इङ् इत्यत्र, तद्वत् अत्र कन् इत्यत्र अर्थवत्वं नास्ति। तद् कुतः अर्थवत्वं नास्ति?
यावशब्दादपि तदर्थप्रतीतेः कन् रहितात् यावशब्दादपि तस्य अर्थस्य प्रतीतिः भवति। अतः कन् तत्र निरर्थकः। कन् निरर्थकः, तत्र कोऽपि विशेषः प्रतीतौ कन् घटितस्य शब्दस्य प्रयोगे कृते तज्जन्य प्रतीतौ कोऽपि विशेषः भवति वा? नास्ति। कन् रहितस्य शब्दस्य याव शब्दस्य प्रयोगे कृते तज्जन्य प्रतीतौ यः अर्थः भासते स एव अर्थः कन् घटितस्य शब्दस्य प्रयोगेपि तज्जन्य प्रतीतौ भासते इति कृत्वा तत्र कन् इत्यस्य अनर्थकत्वमेव अस्ति, विशेषाधायकत्वं नास्ति। उच्यताम्। औषधेश्च विभक्ताव प्रथमायाम् अकर्तरी च कारके इति विभक्तिकारक ग्रहणाभ्यां नैव युक्तन्यायस्य अनित्यत्वकल्पनाच्च इदमेकम् अपरमपि दूषणम्। भवद्भिः किमुक्तम्? अर्थवत्वेन सादृश्यं ग्रहीष्यते, अर्थवत् अधातुरिति पर्युदासेन अर्थवत्वस्य लाभः भविष्यति। किन्तु अर्थवत्वेन भवद्भिः सादृश्यं धर्तुं न शक्यते, यतोहि धातुत्व व्यापकीभूतः धर्मः न भवति अर्थवत्वम्। प्रत्यय अप्रत्ययः इति पर्युदासेनापि तत्र अर्थवत्वस्य लाभः भवितुं नार्हति, यतोहि प्रत्ययत्व व्यापकीभूतः धर्मः अपि नास्ति खलु। तर्हि एकं तु सादृश्यं धर्तुं नैव शक्यते अर्थवत्वेन। अपरं येन न्यायेन, यस्य न्यायस्य भवद्भिः प्रवृत्तिं स्वीकृत्य अर्थवत्वेन सादृश्यं गृह्यते इति उच्यते, सः न्यायोपि अनित्यः वर्तते। कथम् अनित्यः? तर्हि औषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रे विभक्तिग्रहणमस्ति। अप्रथमायाम् इति इत्यत्र प्रथमा पर्युदासः वर्तते। तर्हि प्रथमा पर्युदासः अस्ति चेत् प्रथमा भिन्नस्य प्रथमा सदृशस्य ग्रहणम् अप्रथमायाम् इत्यनेन भविष्यति। तर्हि प्रथमा भिन्नः प्रथमा सदृशः विभक्ति धर्तुं शक्यते एव, तत्र पर्युदासेनैव विभक्तेः लाभे सिद्धे। सूत्रे विभक्तिग्रहणं व्यर्थं, तदेव व्यर्थीभूय नैव युक्तन्यायस्य अनित्यतां ज्ञापयति। नैव युक्तन्यायः अनित्यः, न प्रवर्तते सर्वत्र न प्रवर्तते नैव युक्त। अतः अत्र विभक्तिग्रहणम् आवश्यकं भवति। अवगतं वा? एवमेव अकर्तरि च कारके इत्यत्र कारकग्रहणम् अपि नैव युक्तन्यायस्य अनित्यत्वे ज्ञापकम्। अकर्तरि इति अस्ति, कर्तृभिन्ने कर्तृसदृशे इत्यर्थः कर्तुं शक्यते। कर्तृभिन्नः कर्तृसदृशश्च कारक एव, कारकं गृह्यते, तत्र सादृश्यं कारकत्वेन स्वीकृत्य कारकम् इत्यस्य लाभः भवितुम् अर्हति। तथा च सूत्रे कारके ग्रहणं व्यर्थम्। तर्हि औषधेश्च विभक्तौ अप्रथमायाम् इत्यत्र विभक्तिग्रहणात्, अकर्तरि च कारके संज्ञायाम् इत्यत्र च कारकग्रहणात् अस्य न्यायस्य अनित्यत्वं ज्ञायते। तथा च अयं न्यायः अनित्यः। अनित्यः इति कृत्वा अस्य अत्र प्रवृत्तिः भवेदेव इति नियमो नास्ति। तथा च अयं न्यायः अत्र न प्रवर्तते इति पूर्वपक्षिणः आशयः अस्ति। एवञ्च अस्य न्यायस्य प्रवृत्तिं स्वीकृत्य भवद्भिः अर्थवत्वे, एकं तु अर्थ अस्य न्यायस्य प्रवृत्तिस्वीकारेपि अर्थवत्वेन सादृश्यं ग्रहीतुं न शक्यते, किञ्च अस्य न्यायस्य प्रवृत्तिरपि अत्र नैव भवितुमर्हति तस्य न्यायस्य अनित्यत्वात् इति पूर्वपक्षिणः आशयः। उच्यताम्, अग्रे उच्यताम्, अग्रे पठ्यताम्। अत्रेदं वक्तव्यं धातुरनर्थक इति तद्व्याहतम्। इदानीं समाधानग्रन्थः। अत्र इदं वक्तव्यं मया भट्टोजिदीक्षितेन इदं वक्तव्यमस्ति। यत्तु पर्युदासूनार्थवत्वं गमयति इत्यादि अनर्थकयोरपि धातुप्रत्ययोः दर्शनात्
इत्यादि ग्रन्थेन यत् खण्डितम् अस्ति तान् प्रति इदं वक्तव्यम्। यत् भवद्भिः उच्यते अत्र अधीङ् इत्यत्र धातुः अनर्थकः इति उक्तम्। इङ् अनर्थकः इति उक्तम्। धातुः अनर्थकः इति यत् भवतां कथनं तत् वदतो व्याघातरूपं वर्तते। धातुः अपि उच्यते अनर्थकः इत्यपि उच्यते, तत् कथं सम्भवति? धातु संज्ञा कस्य भवति? भुवादयो धातवः इति सूत्रमस्ति, तस्य कः अर्थः? क्रियावाचकत्वे सति भ्वादिगणपठितानुपूर्विसदृशानुपूर्विमन्तः इत्युक्ते भ्वादिगणे पठितानां क्रियावाचकानां धातुसंज्ञा विधीयते। तर्हि क्रियावाचकत्वं विना धातुत्वं सम्भवति वा? धातुसंज्ञा भवितुम् अर्हति वा? नैव भवितुम् अर्हति। तर्हि भवद्भिः उच्यते धातुः अनर्थकः। यदि क्रियावाचकः अस्ति चेत् अनर्थकः न भवति। अतः धातुसंज्ञार्थं क्रियावाचकत्वं तु वक्तव्यमेव। तर्हि धातुः इति उच्यते चेत् क्रियावाचकत्वं विना धातुत्वमेव न सम्भवति। धातुः इत्यपि उच्यते अनर्थकः इत्यपि उच्यते, तर्हि वदतो व्याघातः। व्याहतम् इदं तावत् वक्तव्यं, धातुरनर्थकः इति तावत् व्याहतम्। अवगतं वा? विरुद्धम् अयुक्तम् उच्यते। अग्रे क्रियावाचकत्वं विना धातुत्वायोगात्। क्रियावाचकत्वं विना धातुत्वमेव न सम्भवति। अतः धातुः इति उच्यते चेत् अर्थवत्वं तस्य अवश्यं वक्तव्यम्। अग्रे आरोपितं तदिति चेत् सत्यं तावता एव इष्टसिद्धेः। तत् किमुच्यते? भो वस्तुतः धातुः अनर्थक एव भवति। अर्थवत्वम् इति क्रियावाचकत्वम् इति यत् तत्र उच्यते तत्तु आरोपितं। धातौ यत् क्रियावाचकत्वम् इति उच्यते तद् वास्तवं नास्ति, आरोपितम् अस्ति। तर्हि आरोपितमेव क्रियावाचकत्वं तत्र अस्ति, वास्तवं नास्ति इति चेत् एवञ्च अर्थवत्वम् इति मुख्यम् अर्थवत्वं तस्य वक्तुं नैव शक्यते। अतः अनर्थक एव धातुः भवति, न वदतो व्याघातः। अवगतं वा? धातुः अनर्थकः इति कथनं न व्याहतं, व्याहतं नास्ति, यतोहि वस्तुतः अनर्थकः एव अस्ति। आरोपितमेव क्रियावाचकत्वम् अस्ति, वास्तवं क्रियावाचकत्वं तु नास्ति। मया अनर्थकः इति उच्यते किम् अभिप्रायेण? तर्हि वास्तव अर्थवत्वं नास्ति, एतदभिप्रायेण एव उच्यते। एवम् उच्यते चेत् तर्हि सत्यं तथा वक्तुं शक्यते। इत्युक्ते सत्यमिति अर्धाङ्गीकारे सत्यमिति शब्दस्य प्रयोगः प्रायः ग्रन्थे कदा भवति? अर्थम् अङ्गीक्रियते, अर्थं नाङ्गीक्रियते, तदा सत्यमिति शब्दस्य प्रयोगः। किम् अङ्गीक्रियते अस्माभिः? क्रियावाचकत्वम् आरोपितम् इति अङ्गीक्रियते। सत्यम् आरोपितं क्रियावाचकत्वम् अस्ति। तादृशक्रियावाचकत्वमादाय एव तस्य धातुसंज्ञा अस्माभिः क्रियते। अवगतं वा? तर्हि आरोपितं क्रियावाचकत्वमादाय एव अर्थवत्वं यद् वर्तते तत् आरोपितम् अर्थवत्वं तत्रापि अवयवे इङ् इत्यत्र वर्तते एव। पूर्वं भवद्भिः यः व्यभिचारः प्रदर्शितः, धातुत्वस्य सत्त्वेपि तत्र अर्थवत्वं नास्ति, तत्तु न युक्तम्। आरोपितम् अर्थवत्वं तु तत्रापि अस्त्येव। एवञ्च अर्थवत्वं